हरि ओम श्री गुरुभ्यो नमः। भगवद गीता प्रथमोध्यायः श्लोकं 19। सघोषो धार्दराष्ट्राणां सघोषो धार्दराष्ट्राणां हृदयानि व्यदारयत् हृदयानि व्यदारयत् नभश्च पृथ्वीं चैव नभश्च पृथ्वीं चैव तुमुलोभ्यनुनादयन् तुमुलोभ्यनुनादयन् सघोषो धार्दराष्ट्राणां हृदयानि व्यदारयत् सघोषो धार्दराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथ्वीं चैव तुमुलोभ्यनुनादयन् नभश्च पृथ्वीं चैव तुमुलोभ्यनुनादयन् सघोषो धार्दराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथ्वीं चैव तुमुलोभ्यनुनादयन्